ॐ षड्वक्त्र कृत्तिका पुत्र षट्चक्रस्थ कृपानिधे उत्तिष्ठाभीष्टवरद कर्तव्यं लोकरक्षणम्। षड्वक्त्र कृत्तिका पुत्र षट्चक्रस्थ कृपानिधे उत्तिष्ठाभीष्टवरद कर्तव्यं लोकरक्षणम्। उत्तिष्ठोत्तिष्ठ गाङ्गेय उत्तिष्ठ श्रुति संस्तुत उत्तिष्ठ सर्वदेवेश त्रैलोक्यं मङ्गलं कुरु। सुप्रातमस्तु शशिचूडतनूभवाय सुप्रातमस्तु शरणागतवत्सलाय सुप्रातमस्तु शरदिन्दु समाननाय सुप्रातमस्तु समरेन्द्र सुधाप्रियाय सुप्रातमस्तु असुरशूरकुलान्तकाय सुप्रातमस्तु च।